भगवान श्री कृष्ण की लीलाओं में गोपिकाओं के साथ रास की लीला को प्रमुख स्थान प्राप्त है। यदि कहा जाए तो भागवत महापुराण का प्राण यह रासलीला ही है, जिसके पठन, श्रवण और मनन से मनुष्य के मानसिक विकारों का नाश होता है। भगवान की यह लीला अत्यंत गोपनीय होने पर भी वेदव्यास जी ने इस लीला का प्रकाश लोक कल्याण के लिए जगत में किया है। आइए इस रास पंचाध्यायी के मूल 5 पाठों का आप श्रवण करिए। अथैकोनत्रिंशोत्सवः श्रीशुक उवाच भगवानपि तारात्रि शरदोत्फुल्लमल्लिकाः वीक्षरन्तुं मनश्चक्रे योगमायामुपाश्रितः तदोडुराजः ककुभः करैर्मुखं प्राच्याविलिम्पन्नरुणेन सन्तमयि सचर्षणीनामुदगाच्छुचो मृजन् प्रियः प्रियाया इव दीर्घदर्शनः दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरं निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसाः आजग्मुरन्योन्यमलक्षितोद्यमा स यत्र कान्तो जवलोलकुण्डलाः दुहन्त्योऽभिययुः काश्चिद् दोहं हित्वा समुत्सुकाः पयोधिसृत्य संयावमनुद्वास्यापराययुः परिवेशयन्त्यस्तद्धित्वा पाययन्तः शिशून्पयः शुश्रूषन्तः पतीन् कश्चित् दशनन्त्योपास्य भोजनं लिम्पन्तः प्रमर्जन्त्योन्या अंजन्त्यः काशलोचने व्यत्यस्तवस्त्राभरणाः काश्चित् कृष्णान्तिकं ययुः तावार्यमाणाः पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानो नान्यवर्तन्त मोहिताः अन्तर्गृहगताः काश्चिद् गोप्यो लब्धविनिर्गमाः कृष्णं तद्भावनायुक्ता दध्युर्मीलितलोचनाः दोषः प्रेष्ठविरह तीव्रतापधुताशुभाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गलाः तमेव परमात्मानं जारबुद्ध्यापि सङ्गताः जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धनाः राजोवाच कृष्णं विदुः परं कान्तं नातु ब्रह्मतया मुने गुणप्रवाहो परमस्तासां गुणधियां कथं श्रीशुक उवाच उक्तं पुरस्तादेतत्ते चैद्यसिद्धिं यथा गतः दुषन्नपि हृषीकेशं किमुताधोक्षजप्रियाः नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नप अव्यवस्याप्रमेयस्य निर्गुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहमैक्यं सौहृदमेव च नित्यं हरौ विदधतो यान्ति तन्मयतां हिते न चैवं विस्मयः कार्यो भवता भगवत्यजे योगेश्वरेश्वरे कृष्णे यत् एतद् विमुच्यते तादृष्ट्वान्तिकमायाता भगवान् ब्रजयोषितः अवदद्वदतां श्रेष्ठो वाचः पैशैर्विमोहयन् श्रीभगवानुवाच स्वागतं वो महाभागाः प्रियं किं करवाणि वः व्रजस्यानामयं कच्चिद् भ्रूतागमनकारणं रजन्येषा घोररूपा घोरशत्रुनिषेविता प्रतियात् व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमा मातुरः पितरः पुत्रा भ्रातरः पतयश्च यः विचिन्वन्ति ह्यपश्यन्तो माक्रध्वं बन्धुसाध्वसं दष्टं वनं कुसुमितं राकेशकररञ्जितं यमुना निरलीलैजत्तरुपल्लवशोभितं तद्यातमाचिरं गोष्ठं शुश्रूषध्वं पतीं सती क्रन्दन्ति वत्सा बालाश्च तान् पाययत दुह्यतो अथवा मदभिस्नेहात् भवत्यो यन्त्रिताशयाः आगता ह्युपपन्नं वः प्रीयन्ते मयि जन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्यः प्रजानां चानुपोषणं दोषीलो दुर्भगो वृद्धो जड़ो रोग्यन्धनोऽपि वा पतिः स्त्रीभिर्न हातव्यो
लोकेप्सु भिरपातकी आस्वर्ग्यमयसस्यं च फल्गुकृक्षं भयावां जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रिया श्रवणात् दर्शनात् ध्यानान् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतीयात् ततो ग्रहान्। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभासितं विषण्णा भग्नसङ्कल्पाश्चिन्तामापुरदुरत्ययां कृत्वा मुखान्यवशुचः श्वसनेन शुष्यद् बिम्बाधराणि चरणेन भुवं लिखिन्त्य अस्यैरुपात्तमसिभिः कुचकुङ्कुमानि तस्थुर्मृजन्त्य उरुदुःखभरा स्वतूष्णीम् प्रेष्ठं प्रियेतरमिव प्रतिभासमानं कृष्णं तदर्थविनिवर्तित सर्वकामा नेत्रे विमज्य रुदितोपहते स्म किञ्चित् संरम्भगदगदगिरो ब्रुवतानुरक्ता गोप्य ऊचुः मैवं विभोर्हति भवान् गदितुं न संसं सन्त्यज्य सर्वविषयांस्तव पादमूलं भक्ता भजस्व दुर्वग्रहमात्यजा त्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षून् यत् यत्पत्यपत्यसुहृदा मनुवत्तिरङ्ग स्त्रीणां स्वधर्म इति धर्मविदा त्वयोक्तम् अस्त्वेव मे तदुपदेशपदे त्वयि प्रेष्ठो भवान् तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयि रतिं कुशला स्व आत्मन् नित्यप्रिये पतिसुता दिभिरार्तिदैः किम् तन्नः प्रसीद परमेश्वरमास्मच्छिन्द्या आसाम्भृतां त्वयि चिरादरविन्दनेत्रो चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशत्युत्करावपि गृह्य कृत्ते पादौ पदं न चलतस्तव पादमूलात् यामः कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वद्धरामृतपूरकेण हासावलोककलगीतजरक्षयग्निं नो चेद्वयं विरहजाग्नुपयुक्तदेहा ध्यानेन यामपदयो पदवीं सखेते यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्म तत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमिता बत पारयामसि यत्पदाम्बुजरश्च जर श्रीयत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्युजुष्टं यस्याश्ववीक्षणकृते न सुरप्रयास तद्वद्वयं च तव पादरजः प्रपन्ना तन्नः प्रसीद व्रजिनार्दन तेऽङ्घ्रिमूलं प्राप्ता विसज्य वसतिस्त्वदुपासनासा त्वत्सुन्दरस्मितनिरीक्षण तीव्रकाम तप्ताप्तमनां पुरुषभूषण देहि दासं वीक्षालकाव्रतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकं दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षः श्रियैकरमणं च भवाय दास्यः कास्त्रङ्गते कलपदा यतमूर्छितेन सम्मोहितार्य चरितान्न चले त्रिलोक्यां त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुममृगां पुलयकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथादिपुरुषः सुरलोकगोप्ता तन्नो निदेहि करपङ्कजमार्तबन्धु तप्तस्तनेषु च शिरस्सु च किङ्करीणां। श्रीशुक उवाच इति विक्लबितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपीरात्मा रामोऽप्यरिरमत् ताभिः समेताभिरुदारचेष्टितः प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासद्विजकुन्ददीधितिर्दरो च तैणाङ्क एवोडुभिर्वृतः उपगीयमान उद्गायन् वनिता शतयूथपः मालां बिभ्रद् वैजयन्तीं व्याचरन् मण्डयन् वनं नद्याः पुलिनमाविश्य गोपीभिर्हिमबालुकं रेमे तत्तरलानन्द कुमुदामोदवायुना वायुप्रसारपरिरम्भकरालकोरु निविस्तनालभनर्मणखाग्रपातैः मुत्तम्भयन् रतिपतिं रमयाञ्चकारो एवं भगवतः कृष्णा लब्धमाना महात्मनः
आत्मानं मे निरेस्त्रीणां मानिन्योऽभ्यधिकं भुवि तासां ततसो भगमदं वीक्षमानं च केशवः प्रशमाय प्रसादाय तत्रैवान्तरधीयतो। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवत रासक्रीडा वर्णनम नामैकोनत्रिंशोत्सवः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ त्रिंशोत्सवः। श्रीशुक उवाच अन्तर्हिते भगवती सहसैव व्रजाङ्गनाः अतर्प्यस्तमचक्षाणाः करिण्य इव यूथपं गत्यानुरागस्मितविभ्रमैक्षितैर्मनोरमालापविहारविभ्रमै आक्षिप्तचित्ता प्रमदा रमापतेस्तत्तास्ता विचेष्टा जगरहुस्तदात्मिका गतिस्मितप्रेक्षणभाषणादिषु प्रिया प्रियस्य प्रतिरूढमूर्तय असावहं त्वित्यबलास्तदात्मिका नवेदिषु कृष्णविहारविभ्रमा गायन्त उच्चैरमुमेव संगता विचिक्युरुन्मत्त कवद्वनाद्वनं पप्रक्षुराकाशवदन्तरं बहिर्भूतेषु सन्तं पुरुषं वनस्पतीन् दष्टो वः कच्चिदस्वत्प्लक्षनग्रोधनो मनः नन्दसूनुर्गतो धृत्वा प्रेमहासावलोकनैः कच्चित् कुर्बकाशोक नागपुन्नागचम्पकाः रामानुजो मानिनी नामितो दर्पहस्मितः दर्पहरस्मितः कच्चित् तुलसी कल्याणी गोविन्दोच्चरणप्रिये सह त्वालीकुलैर्बिभ्रत् दष्टस्तेति प्रियोच्युतः मालत्यदर्शि वः कच्चित् न मल्लिके जातियूतिके प्रीतिं भोजनयत् यातः करस्पर्शेन माधवः च्युतप्रियालपनसा सनको विदार जम्बर्कबिल्व बकुलाम्रकदम्बनिपायेन्ने परार्थभवका यमुनोपकूला संसन्तु कृष्णपदवीं रहितात्मनाम्नः किं ते कृतं चितितपो बत केशवाङ्घ्रि स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासि अप्यङ्घ्रिसम्भव उरुक्रमविक्रमाद्वा आहो वराह वपुषः परिरम्भणेन अप्येडपत्न्युपगतः प्रिययेह गात्रैस्तन्वन् दशां सखिसुनिर्वृतिमच्युतो वः कान्ताङ्गसङ्गकुचकुङ्कुमरञ्जिताया कुन्दस्सजः कुलपतेर्हवातिगन्धः बाहुं प्रियांशु उपधाय गृहीतपद्मो रामानुजतुलसीकालिकुलैर्मदान्धैः अन्वीयमान इह वस्तरवः प्रणामं किं वाभिनन्दति चरणप्रणयावलोकै प्रक्षत्ते मालता बाहु नप्याश्लिष्टा वनस्पते नूनं तत्करजस्पृष्टा बिभ्रत्युत्पुलकान्यहो इत्युन्मत्तवचो गोप्यः कृष्णान्वेषणकातरा लीला भगवतस्तास्ता यनुचक्रुस्तदात्मिका कस्याश्चित् पूतनायन्त्याः कृष्णायत्नपिबत्स्तनं तोकायित्वा रुदन्त्यन्या पादाहञ्छकटायतीं ध्यत्यायित्वा जहारान्यान्मेका कृष्णार्भावनां रिङ्गयामास काप्याङ्घ्रीकर्षन्ति घोषणेष्वनैः कृष्णारामायिते द्वे तु गोपायन्त्यश्च काश्चन वत्सायतीं हन्ति चान्या तत्रैका तु बकायतीम् आहूय दूरगा यद्वत् कृष्णस्तमनुकुर्वतीं वेणुं क्वणन्तीं क्रीडयन्तीमन्याः संसन्ति साध्विति कस्याचित् स्वाभुजं न्यस्य चलन्त्याः परा ननु कृष्णोऽहं तस्य तपगतिं ललितामिति न तन्मनाः मा भयश्च वातवर्षाभ्यां तत्राणं विहितं मया इत्युक्तैकेन हस्तेन यत्तन्त्यूनिदधेम्बरम् आरुह्यैका पदाक्रम्य शिरस्याः परां नप तुष्टा हे गच्छ जातोऽहं खलानां ननु दण्डधृक्
तत्रैकोवाच हे गोपा दावाग्निं पश्यतोल्बणं चक्षुंस्यास्वापि दद्धम्बो विधास्ये क्षेममञ्जसा बद्धान्यया सजा काचित् तन्वी तत्र उलूखले भीता सदृक्पिधायास्यं भेजे भीतिविडम्बनम् एवं कृष्णं प्रक्षमाना वृन्दावनलतास्तरून् व्यचक्षत वनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयद्वादिभिः तैस्तैपदैस्तत्पदवी मनवीक्षन्त्योग्रतो बलाः यद्बद्ध्वा पदैः सुप्रक्तानि विलोक्यार्ता समाब्रुवन् कस्यापदानि चैतानि यातायानन्दसूनुना अंसन्यस्तप्रकोष्ठाय करेणो करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो यामनयधरः धन्या अहो अमी आल्यो गोविन्दाहं गोविन्दाङ्घ्र्याब्जरेणवः यान् ब्रह्मेशो रमादेवी दधुर्मूर्धन्यघनुत्तये तस्या अमौनिनः क्षोभं कुर्वन्त्यच्च हि पदानि यत् यैका प्रहत्य गोपीनां रहो भुङ्क्ते च्युताधरं न लक्ष्यन्ते यदा पदान्यत्रो तस्या नूनं तृणाङ्कुरैः खिद्यत् सुजाताङ्घ्रितला मुन्निन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधूं गोप्यः पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपितां कान्ता पुष्पहेतुर्महात्मना अत्र प्रसूना वचः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे एते पश्यता सकले पदे केशप्रसाधनं तत्र कामिन्यः कामिना कृतं तानि चूडयता कान्ता मुपविष्टमिह ध्रुवं रेमे तया चात्मरत् आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यं स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताश्चेरुर्गोप्यो विचेतसः यां गोपीमनयत् कृष्णो विहायान्याः स्त्रियो वने सा चामेने तदात्मानं वरिष्ठं सर्वयोषितां हित्वा गोपीकामयाना मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुं नय मां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्ध आरोह्यतामिति ततश्चान्तर्दधे कृष्णः सा वधूरन्वतप्यत हा नाथ रमणप्रेष्ठ क्वासी क्वासी महाभजो दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्वीक्षन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददशुः प्रियविश्लेष मोहितां दुःखितां सतीं तयां कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययुः ततो विषन्वदं चन्द्र ज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निबभ्रतुः स्त्रियः तन्मनस्कास्तदालापास्तद्विचेष्टास्तदात्मिका तद्गुणानेव गायन्त्यो नात्मागाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्याः कृष्णभावनाः समा तमवेता जगुः कृष्णं तदागमनकाङ्क्षिताः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम त्रिंशोत्सवः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथैकत्रिंशोत्सवः। गोप्य ऊचुः जयति तेऽधिकं जन्मना व्रजः शयत इन्दिराशश्वतत्र हि दयितदृश्यतां दीक्षुतावकाश त्वयि धृता सवस्त्वां विचिन्वते शरदुदासये साधुजात सत् सर्षिजोदर श्रीमुषादशा सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वद विषजलाप्ययाद व्यालराक्षसात् वर्षमारुतात् वैद्युतानलात् वृषमयात्मजात् विश्रुतो भयात् सबते वयं रक्षिता मुहुर्नखलु गोपिका नंदनो भवा नखिलदेहिना मंत्रात्मदृक् विघ्नसातितो विश्वगुप्तये सख उदयीवान् सात्वतां कुले विरचिता भयं विष्णुधुर्यते चरणमीयुषां संस्थितिर्भयात् करसरोरुहं कान्तकामदं शिरसिदेयिनः श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषितां निजजनस्मयध्वंसनस्मितः
भज सखे भवत्किङ्करी स्मनो जलरुहाननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तरणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कर्णकुचेषु नः करुन्धयच्छयं मधुरया गिरा बल्गुवाक्यया बुधमनोज्ञया पुष्करे क्षण विधिकरीरिमा वीरमुह्यति रदरसिधुना प्यायस्वनः तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गुणन्ति ते भूरिदा जना प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो याः दुःस्पृशः कुहकनो मनः क्षोभयन्ति चलसि यद् प्रजा चारयन् पशून् नलिनसुन्दरं नाथ ते पदं तिलतृणाङ्कुरैः सीदतीति नः कलिलतां मनः कान्तगच्छति दिनपरीक्षये नीलकुन्तलैर्वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि नः स्वरं वीरयक्षसि प्रणतकामुदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च ते रमणनस्तने स्वर्पयादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवेशमारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानहनिकाननं त्रुटियुगायते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृद्दशां पतिसुतान्वय भ्रातृबान्धवा नतिविलङ्घते तच्युतागता गतिविधस्तवोद्गीतमोहिता कितवयोषितः कस्तजेन्निशि रहसि संविदं रक्षयोदयं प्रहसिताननं प्रेमवीक्षणं बृहदुरहस्यो वीक्ष्य धाम ते मुहुरतिस्पहा मुहते मनः व्रजजनौकसां व्यक्तिरङ्गते व्रजिनहन्त्रलं विश्वमङ्गलं त्यजमनाकचानस्त्वत्स्पहात्मनां स्वजनहृद्रुजां यन्निषूदिनं यत्ते सुजातचरणाम्बुरुहं स्तनेषु भीतासने प्रीदधीमहि कर्कशेषु तेनाटवीमटसि यत्तद् दत्ते न किंस्वेत् कूर्पादिभिर्भ्रमति धीर्भवदायुषां न। जय जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नामैकत्रिंशोत्सवः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ द्वात्रिंशोत्सवः। श्रीशुक उवाच इति गोप्यः प्रगायन्तः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसा तासामाविरभूक्षौरिः स्मयमानमुखाम्बुजः पीताम्बरधरः सग्भिः साक्षान्मन्मथ मन्मथः तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशोऽम्बलाः उत्तस्थ्युयुगपतः सर्वास्तन्वः प्राणमिवागतं काचित् कराम्बुजं क्षौरैर्जगृहेऽञ्जलिना मुदा काचिद्दधार तद्बाहुं मनसे चन्दनरूषितं काचिदञ्जलिनागृह्णा तन्वी ताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधात् एका भ्रकुटिमाबध्य प्रेमसंरभ्यविह्वला ग्रन्थिवैक्षत कटाक्षेपैः सन्दष्टदशनक्षदा अपरा निमिषद्रग्भ्यां तुषाणां तन्मुखाम्बुजम् आपीतमपि नातृप्यत् सन्तस्तच्चरणं यथा तं कच्चिन्नेत्ररन्ध्रेण हृदि कृत्य निमीलचा पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसम्प्लुता सर्वास्ता केशवालोक परमोत्सवनिर्वृता जहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जना ताभिर्विधूतशोकाभिर्भगवानच्युतोद्भृतः विरोचताधिकं तात पुरुषः शक्तिभिर्यथा ताः समादाय कालिन्द्या निर्विश्य पुलिनं विभु विकसन्
विकसत्कुन्दमन्दार सुरभ्य नीलसत्पदं शरच्चन्द्रांशु संदोह त्वस्तदोषातमः शिवं कृष्णाया हस्ततरलाचित्तकोमलवालुकं तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथान्तं श्रुतयो यथा ययुः स्वैरुत्तरीयैकुचकुङ्कुमाङ्कितैरचिक्लपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनं चकास गोपी परिषद्गतोर्चितस्तैलोक्यलक्ष्मेकपदं वपुर्दधत् प्रभाजयित्वा तमनङ्गदीपनं सहासलीलेक्षण बिभ्रमभ्रुवा संस्पर्शनेनाङ्कृताङ्घ्रिहस्तयो संस्तुत्य ईषत् कुपिता बभासिरे गोप्य ऊचुः भजतो भजन्त्येक एक एतद्विपर्ययं लोभयांश्च भजन्त्येक एतन्नो ब्रूहि साधु भोः। श्री भगवान उवाच मिथो भजन्ति ते सख्यः स्वार्थैकान्त्योद्यमाहिते न तत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा भजन्त्य भजतो ये वै करुणां पितरो यथा धर्मो निरपवादोत्र सौहृदं च सुमध्यमा भजतोऽपि न वै केचिद् भजन्त्यो भजतः कुतः आत्मा रामा ह्याप्तकामा अकृतज्ञा गुरुद्रुः नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशा मनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थो जितलोकवेद स्वानां हि वो मयि अनुवृत्तये बला मया परोक्षं भजतातिरोहितं मासूयितुमर्हत तत् प्रियं प्रिया न पारयेऽहं निरवध्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वः या मा भजन दुर्जरगेह संकला संभ्रश्च तदवः प्रतियातु साधुना। जय जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपी सान्त्वनं नाम 300 अथ त्रयस्त्रिंशोत्सवः। श्रीशुक उवाच इत्थं भगवतो गोप्य श्रुत्वा वाचा सुपेशला जहुर्विरहजं तापं तदङ्गोपचिताशिषः तत्रारभत गोविन्दो रासक्रीडामनुव्रतैः श्रीरत्नैरन्वितः प्रीतैरन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कंठे स्वनिकटं तृतीयः यं मन्येरन् नभस्तावत् विमानशतसङ्कुलं दिवौकसां सदाराणामसुख्यापहृतात्मनाम् सप्रियाणामभूच्छब्दस्तुमुलो रासमण्डले तत्रातिसुशुभेताभिर्भगवान् दैवकीसुतः मध्ये मणीनां हैमानां महामरकतो यथा पादन्यासे भुज विद्युतभिः सस्मितैर्भूविलासैर्भज्जन्मध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः शुद्ध्यन्मुख्यः कबररसना ग्रन्थयः कृष्णबद्धौ गायन्त्यस्तं तडित इव मेघचक्रे विरजुः उच्चैर्जगुर्नत्यमाना रक्तकण्ठ्यो रतिप्रिया कृष्णाभिमर्षमुदिता यद्गीतेनेदवामृतमावृतं काचित् समं मुकुन्देन स्वरजातिरमिश्रिता उन्निन्ये पूजिता तेन प्रीयता साधु साध्विति तदेव ध्रुवमुन्निन्ये तस्यै ज्ञानं च बहवदात् काचित् रासपरिश्रान्ता पार्श्वस्थस्य गदाभृत जग्राह बाहुना स्कन्धं श्लथद्वलयमल्लिका तत्रैकांशगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाघ्राय हृष्टरोमा चुचुम्बः कस्याश्चिन्नाट्यविक्षिप्तकुण्डलत्विषमण्डितं गण्डं गण्डे सन्दधत्या आदात्ताम्बूलचर्वितं नत्यन्ती गायति काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं शान्तादातस्तनयो शिवं गोप्यो लब्धाच्युतं कान्तं श्रिय एकान्तवल्लभं गृहीतकण्ठ्यस्तद्दोर्भ्यां
गायन्तस्तं विजहृरे कर्णोत्पलालकविटङ्ककपोलधर्मं वक्त्रश्रियो वलयनूपुरगोव कर्णोत्पलालकविटङ्ककपोलघर्म वक्त्रश्रियो वलयनूपुरघोषवाद्यै गोप्यः समं भगवता ननतो स्वकेशस्रजो भ्रमरगायकरासगोष्ठ्याम् एवं परिष्वङ्गकराभिमर्श स्निग्धे क्षणोदाम विलासहासै रेमे रमेशो व्रजसुन्दरीभिर्यथार्भकः स्वप्रतिबिम्बविभ्रमः तदङ्गसङ्गप्रमुदाकुलेन्द्रिया केशान्दुकूलं कुचपट्टिकाम्बा नाञ्जः प्रतिभ्योढुमलं व्रजस्त्रियो विशस्तमालाभरणाकुरुद्वः कृष्णविक्रीडितं वीक्ष्य मुमुखे च रस्त्रियः कामार्जिता शशाङ्कश्च सगणो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपैघोषितः रेमे सा भगवांस्ताभिरात्मा रामोऽपि लीलया तासामतिविहारेण शान्तानां बन्धनानि सह प्रामर्जत तरुणः प्रेम्णा सन्तमेनाङ्गपाणिना गोप्य स्फुरत्पुरटकुण्डलकुन्तलत्रिडगण्डस्या सुधितहासनिरीक्षणेन मानं दधत् ऋषभस्य जगुः कृतानि पुण्यानि तत्करुः स्पर्शप्रमोदा ताभिर्युतः समपोहित मंगसंगघ्रष्टसजसकुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिर्नुद्धृत आविशद्वा शान्तो गजीभिर्भराडिभिन्नसेतु सोम्भस्यलं युवतिभिः परिषिच्यमान प्रेम्णोचितप्रहसतिभिस्तस्ततोङ्गवैमानिकैकुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरति रत्र गजेन्द्रलीलः ततश्च कृष्णो पवने जलस्थलप्रसूनगन्धनलिजुष्टदिक्तटे चचार भृङ्गप्रमदागणाव्रतो यथा मदच्युत दुर्दः करेणुभिः एवं शशाङ्का सुविराजिता निशा सत्यकामो निवृत्ता बलागणा सिसेव आत्मन्यरुबद्धसौरतः सर्वासरत्काव्यकथा रसाशयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवानंशेन जगदीश्वरः सा कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिं कृष्टवान् वै जुगुप्सितं किमभिप्राय एतं नः संशयं चिन्तिसुब्रतो श्रीशुक उवाच धर्मव्यतिक्रमो दृष्टो ईश्वराणां च साहसं तेजीयसां न दोषाय वहने सर्वभुजो यथा नैतत्सामाचरेज्जातु मनसापि यनीश्वर विनसत्याचरन्मोढ्याद्यथा रुद्रोऽब्धिजम्भिषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत् स्वावचो युक्तं बुद्धिमास्तत् समाचरेत् कुशलाचरितेनैषामिह स्वार्थो न विद्यते विपर्ययेण वानर्थो निरहंकारिणां प्रभो किमुताखिलसत्त्वानां तिर्यं मर्त्यदिवौगसाम् ईशितुश्चेति शितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविद्युताखिलकर्मबन्धा स्वैरं चरन्ति मुनयोऽपि न ग्रह्यमाना तस्येच्छया वपुषः कुत एव बन्धः गोपीनां तत्पत्नीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमाश्रितः भजते तादृशी क्रीडा या श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमाना स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवतप्रिया विक्रीडितं व्रजवधूभिरिदं च विष्णुः श्रद्धान्वितोऽनु शृणुवादथ वर्णयेद्
यः भक्तिं परां भगवती प्रतिलभ्य कामं भरद्रोगमास्व पहिनोत्यचिरेण धीर। जय जय श्रीमद्भागवते महापुराणे पारमहंस संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडा वर्णनं नाम त्रयस्त्रिंशोत्सवः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।